वृत्तोत्फुल्ल विशालाक्षं विपक्षक्षय दीक्षितं निनादत्रस्त विश्वांडं विष्णुमुग्रं नमाम्यहं सर्वैरवध्यतां प्राप्तं सकलौघं दितेस्सुतं नखाग्रैः शकलीचक्रे यस्तं वीरं नमाम्यहं पादावष्टब्धपातालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं ज्योतिं शर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्दितेजसा यस्य तं ज्वलन्तं नमाम्यहं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो नमाम्याद्यं तमहं सर्वतोमुखं नरवत्सिंहवच्चैव रूपं यस्य महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहं यन्नामस्मरणाद्भीताः भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहं सर्वोपियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहं साक्षात् स्वकाले संप्राप्तं मृत्युं शत्रुगणानपि भक्तानां नाशयेद्यस्तु मृत्युमृत्युं नमाम्यहं नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नुते तं नमाम्यहं दासभूतास्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहं शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत्तस्य श्रीर्विद्यायुश्च वर्धते। यज्ञार्हश्रेष्ठतमं कर्मा